ॐ शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासम् वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यञ्जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये यदन्यत् तन्वा वाचाधिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्मै यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत् स्वच्छत्वाद्यदच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे प्रवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाभ्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्स्वरूपम् सत्त्वं धृत्वा दधासि स्वमहिम विभवाकुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिष्ठङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः संसिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुधर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवाः कथौ वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्
नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिम् च इत्थन् निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमथ्युः प्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् वैयुच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः वञ्चात्मा राम ये वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणाम् तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्ता तद्वार्तागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकम् श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभम् वद्रूपौ वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवात्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यावत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेम स्थैर्यमयाद चापलबला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञता न वसुधा निष्यन्द सन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्म ज्ञानमयाधृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्य फलै यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वौ व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो
त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्म पटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथेऽथवापि चिततामायान्ति किन्तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रताद्भुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकम् भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीय क्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसर परिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूताभिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रो माञ्चो गलित बहुहर्षाशुशृणिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदवदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन
किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयादहन्तावद्देव प्रकितविविधार्थ प्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्त्यो व्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्या स्महे भवदुपासनो मुखाः अस्फुटेव कुशिते प्रयत्नतः हारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे मयि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजसुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूढतः साधमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणाढ्यते ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सौविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलज्जो महत्प्रकृति सप्तकावृतीः तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम्
व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्-प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपराधकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्यात् सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयम् माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् स विकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोऽपि बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्रिविधतामासाद्य वैकारिकः भूयस्तैजस तामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्योम ततः सर्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोऽथ चरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्य कर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्ड निर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविध सूक्तिभिर्नुत गुणस्तत्त्वान्यमुन्या विशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डौ व्यथाः अण्डन्तः खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाः वयम् साहस्रैकरपादमूर्धनिवहै निश्चेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु
किञ्चोरुभागयुगलौ वितलातले द्वे श्रोणीतलं जगन्मम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु हालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलन् द्रुहिणस्य विग्रेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणश्च दशनाश्चमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धावयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगन्तव धर्मदेवः पृष्ठन् त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयां भुजाक्षः कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्र सैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुचारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यः सरित्समुदयस्तरवश्च रोमजीयादिदौ वपुरनिर्वचनीयमीशः ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम् यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानासि तृक्षारतः सोऽयौ विश्वविसर्गदयः सम्पश्यमान स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तत्थिवाम् तावत्त्वं जगतां पतेत पतपेत्येवं हि वैहायसीम् वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेध्वाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः
तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपौ जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्य गात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदी प्राकृती श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशां तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितम् आवृण्वानमुदारमन्दहसितस्यन्दः प्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् सृष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संहृत सम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानन्तदापादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्दन्दोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघृताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनम् वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवन्तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्थमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वच्चलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीयात् गयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्
निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुपकुड्बलन्ते कलेबरात्तोय पथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितराौ विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिम् निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् चेति अष्टमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुके कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलाकृतिदिशो विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरे दृढसमाधिबन्धोल्लसत्प्रबोधदिशि स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुम् मणिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् तदाय कुसुमप्रभम् गलतलोल्लसत्कौस्तुभम् वपुस्तदै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितः प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्यादृशो कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबन्धिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहम् कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदितचेतसौ वेदसम् शतं कृततपस्ततः खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपात्रसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवभृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितीरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकम् सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूर्हमयानि तथा तिरश्चाम् जातिम् मनुष्य निवहानपि देवभेदान्
मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्टभयदा कृतिरुद्रसङ्गसम्पूर्यमाण भुवनत्रयतीतचेताः मामा प्रजा सृजत पश्चर्मङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यार्थसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्माधिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलाभूत् वद्बोधितैः सनकदक्षमुखैः स्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्तद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदिक्षून् भवनौ विविक्षून् त्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सात्विकचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ सम्रम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्या वथ काश्यपात्तौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम्
रुषाण्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवात्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्भाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तम् निशम्य बभ्राम गवेषयं स्वाम् भक्तैकदृश्यः स कृपानिधे त्वम् निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनौ वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् चेति एकादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यविनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरताौ विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जित्घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुगुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवानद्धिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सौवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कितैव कपीवरात्मा उद्धूत घोरसलिलो जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युत्थरणवर्णनम् चेति द्वादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोदशं दशकम् हिरण्याक्षवदवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घा परिमिते त्वद्भक्तो गत्वा तनुजमपि निन्दं स्तव फलम् स मायावी विष्णोर्हरति भवदीया वसुमतीम्
प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधाय प्रसभमुदयुङ्क्तामुधविध्यौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोत्पुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिंस्तव खलु कदायान्धिति भुवः गदाघाताद् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधान्नोरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति वैच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गिरिष्टाभिर्मुष्टिप्रभृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयन्तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपददृशिभिः श्लाघितहृतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् स्वच्छिन्दो रोमस्वपि कुशगणश्चक्षुषि धृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरयिडा ग्रहाजिः ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्य मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकम् कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनम् चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्तमाख्यः गृहिणच्छाय भवस्तदीयवाचा हृतसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रम् विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वम् वपुराविस्फुरुषेष्मकर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः
कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतोऽभूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगाकर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिम् तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्याम् दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानाम् प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह्य गुणसक्ता बन्धकृत्येष्वसक्ता कृदुपरुन्धे भक्तियोगस्तु शक्तिम् मदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि साक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयम् यदि तु सजति तस्यान् तद्गुणान् स्तम्भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधाङ्कम् रुचितुलिततमालम् शीलयेतानुवेलम् कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः मम गुणगणलीलाकर्णनैः कीर्तनाद्यैः मयि सुरसरिदादोघः प्रक्ष्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्रीः कपिलतनुरिति त्वन्देवहूत्यैनगादीः अहह बहुलहिंसां सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वन् देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्ठे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तूदक्पदार्थम् कपिलतनुरिति त्वन्देवहूत्यैन्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिम्
कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहूत्या त्वत्पदाम्भोज भक्तिम् सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढन्त्वन् तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशम् नाम पञ्चदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षोडशं दशकम् नरनारायणावतारवर्णनम् दक्षयागवर्णनम् च दक्षो विरिञ्च तनयोऽथ मनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाम् च स्वाहां हविर्भुजि सतिम् गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणन् नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्तरान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यम् सहस्रकवचम् कवचैः परीतम् साहस्रवत्सर तपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वम् भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोधते शमतपोबलनिःसहात्मा दिव्याङ्गना परिवृतम् प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्ष विशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्त्वत्याथ जगदे मृदुहासभाजा भीत्यालमङ्गज सुराङ्गणावः मन्मानसन्त्विह जुषुध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषाम् प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनाद्य यस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुस्त त्वयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव तक्षस्तु धातुरतिलालनया रजोन्धः नात्याधृतस्त्वयि च कृष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तानुमेव शर्वम् यज्ञे च वैरपि शुने स्वसुताव्यमानीत् क्रुद्धेशमर्धित मखः स तु कृत्तशीर्षः देवप्रसादितहरादथलध्वजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनम् दक्षयागवर्णनम् चेति षोडशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकम् ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा
त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुष्टुतरा सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूयात् वन्मोहिते पितरि पश्यति दारवश्ये दूरन् दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्म गतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिरुज्वसिते दिगन्ते देवार्थितत्स्वमुदयत् करुणाद्रचेताः त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तम् दृग्भ्यान्निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युच्चिषित्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्न हृदया घनदादुपेतात् त्वद्भक्तिमेव सुदृढाम वृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समन्ध्रुवपते मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधी स्वम् वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरोत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः चापाग्नौ शलभ दशामनायिवेनः तन्नाशात् खलजनधीरुकैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपतिष्ठैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनात्याकबलितसम्पदम् धरित्रीम् आक्रान्तन्निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु
अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुपस्त्वम् आत्मानैयजति मुखैस्त्वयि त्रिधामन् आरभ्ये शततमवाजिमेध यागे स्पर्धालुशतमख एत्यनीच वेषः कृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं हरिति वाजिनं हरन्तम् वह्नौतं मुनिवरमण्डले जुहूषौ वृन्दाने कमलभवे क्रतोस्तौ संसर्गं मधुरिपुमानिमैक्षथा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठात्सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमवनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनविंशं दशकम् प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरतावशापिते पयोनिधिं पश्चिममेत्य तट्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममीर्जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुवन्न शीघ्रता बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवद्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमासामागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तक्षणाच्च माम् प्रयास्य येथिन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनः तरून् वृथा दहन्तो द्रुहिणेन वारिताः द्रुमश्च ददताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ विंशतितमं दशकं वृषभयोगीश्वरचरितवर्णनम् प्रियवृतस्य प्रियपुत्रभूताः आग्नेध्रराजा दुदितोऽभिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म
अभिष्टुतस्तत्र मुनीश्वरैस्त्वम् राज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रिया नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः वै त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन् निषेवी ततः किलानन्दपदन् पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन् न जनाः ववर्षनास्मिन् जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद्व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजाम् येषां क्षितेशो भरतोऽग्रजन्मा न वा भवन्योगिवराणवान्ये स्वपालयन् भारतवर्षखण्डान् सैकात्वशीसिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नाम् महीमहीनात्मरसाभिलीनः शयोव्रतङ्गो मृगकाकचर्याम् चिरञ्चरन्नाप्य परम् स्वरूपम् दवाहृताङ्गः पुटकाचले त्वम् तापन्ममापाकुरुवातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकविंशतितमं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमदीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्राश्रवोभिर्षिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुम् भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नर्हरिम् भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सर हृत्सुभान्तम् मत्स्याकृतिम् भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृति कर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः संष्ट्रागृघृष्टघनपृष्ठ गरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली
रामात्मकः परिलसन् परिपाहि विष्णु। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् लाक्षेर्करूपमैषाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनि वह्नि रूपम् क्रौञ्चेऽम्भुरूपमथ वायुमयम् च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्गृहैश्च पुच्छादिकेष्ववयवेष्वभिकल्पमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी पुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलाङ्कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्वत् स्मृतिवासना बलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिषिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पार्श्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः क्यू विटिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्त तद्वयीम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निःस्मृतिष्कृता यदग्रहीन्नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनम् दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्य भटैरपासृते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः वदन् भक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकम् दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः
तस्मै वरन्ददिथतां च वधूमसिक्नीम् तस्यात्मजात्वयुतमेष पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये स मुमोच शापम् भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् तौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमय मजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदस्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भजद्भवद्भजन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो सलिल ललितम् चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनम् सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमत्वयमजे मया चितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते